नवदुर्ग आराधना नवदुर्गलश्लोकालु शैलपुत्री वन्दे लाभाय चन्द्रार्थकृतशेखरां वृषारूढं शूलधरं शैलपुत्रीं यशस्विनी ब्रह्मचारिणी ददानकरपद्माभ्यम् अक्षमालाकमण्डलः देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा चन्द्रघण्ट पिण्डजप्रवरारूढ चण्डकोपास्त्रकैरुत्या प्रसादं तनुते मह्यं चन्द्रघण्टेति विश्रुता कूष्माण्ड सुरासम्पूर्णकलशं रुधिराफल्लतमेव च ददानहस्तपद्माभ्यं दास्तु मे स्कन्दमाता सिंहासनगतनित्यं पद्माश्रितकर्वद्वया शुभदास्तु सदा देवी स्कन्दमाता यशस्विनी कात्यायिनी चन्द्रहासोज्वलकरा शार्दूलवरवाहना कात्यायिनी शुभं दत्या देवि दानवगातिनी कालरात्रि एकवेणी जपाकर्णपुरनग्नाकरा स्थित लम्बोष्टिकर्णकाकर्णी वामपादोळसल्लोहलता कण्टकभूषणा का वरमूर्ता ध्वजकृपा कालरात्रिभयङ्करी महागौरी श्वेती श्वेतं वरदरा शुचिः महागौरी शुभं दद्यात् महादेवी प्रमोददा सिद्धदात्री सिद्धगन्धर्वयक्षादेहि असुरैरमरैरपि सेव्यमाना सदा भूयात्सिद्धदासिद्धदायिनी सर्वमङ्गलमाङ्गल्ये शिवे सर्वादसादिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु